गुरुभ्यो नमः। श्री दत्ताष्टकम्। गुरुमूर्तिं चिदाकाशं सच्चिदानन्दविग्रहं निर्विकल्पं निराबाधं दत्तमानन्दमाश्रये। योगातीतं गुणातीतं सर्वरक्षाकरं विभुं सर्वदुःखहरं देवं दत्तमानन्दमाश्रये। अवधूतं सदा ध्यानम् औदुम्बरसुशोभितम् अनघाप्रियविभुं देवं दत्तमानन्दमाश्रये। निराकारं निराभासं ब्रह्मविष्णुशिवात्मकं निर्गुणं निष्कलं शान्तं दत्तमानन्दमाश्रये। अनसूयासुतं देवम् अत्रिवंशकुलोद्भवं दिगम्बरं महातेजं दत्तमानन्दमाश्रये। सह्याद्रिवासिनं दत्तम् आत्मज्ञानप्रदायकम् अखण्डमण्डलाकारं दत्तमानन्दमाश्रये। पञ्चयज्ञप्रियं देवं पञ्चरूपसुशोभितं गुरुपरम्परं वन्दे दत्तमानन्दमाश्रये। दत्तमानन्दाष्टकं यः पठेत् सर्वविद्याजयं लभेत्। दत्तानुग्रहफलं प्राप्तं दत्तमानन्दमाश्रये। एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वसिद्धिमवाप्नोति। श्रीदत्तः शरणं मम। इति श्रीदत्ताष्टकं सम्पूर्णं। शुभम्।